श्रीगुरुभ्यो नमः। हरिः ॐ। श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं। लक्ष्मीनाथसमारम्भां नादयामुनमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां। यो नित्यमच्युतपदाम्बुजयुग्मरुक्मा व्यामोहतस्तदितराणि तृणाय मेने। अस्मद्गुरोर्भगवतोऽस्य दयैकसिन्धोः रामानुजस्य शरणौ शरणं प्रपद्ये। मातापिता युवतयस्तनया विभूतिः सर्वं यदेव निदमेन मदन्वयानाम्। आद्यस्य न कुलपतेर्वकुलाभिरामं श्रीमत्तदङ्घ्रियुगलं प्रणमामि मूर्ध्ना। भूतं सरश्च महदाह्वयभट्टनाथ श्रीभक्तिसारकुलशेखरयोगिवाहानं भक्ताङ्घ्रिरेणुपरकालयतीन्द्रमिश्राणं श्रीमत्पराङ्कुशमुनिं प्रणतोऽस्मि नित्यं। पितामहस्यापि पितामहाय प्राचेतसा देशफलप्रदाय श्रीभाष्यकारोत्तमदेशिकाय श्रीशैलपूर्णाय नमो नमस्तात्। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्य द्विरदवक्त्राद्या पारिषद्या परस्यतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नादाय सीतायाः पतये नमः। रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्स्थं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं गोष्पदीकृतवाराशिं मशकीकृतराक्षसं रामायण महामालारत्नं वन्दे नीलात्मजं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलं। धर्मात्मा सत्यसन्धश्च रामो दाशरथिर्यदि पौरुषे च प्रतिद्वन्द्वः शरैनं जहि रावणिं। तपस्वाध्यायनिरतं तपस्वी वाग्गिरां वरं नारदं परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमन्यत्नमास्ताय दुःखक्षयकरो भव। ततः स कर्मणा तस्य विस्मितो भीमविक्रमः हनुमान् रोषतारां दोषतां राक्षो रक्षोदीपमवैक्षत। ततः स कर्मणा तस्य विस्मितो भीमविक्रमः हनुमान् रोषतां राक्षो रक्षोदीपमवैक्षत। भ्राजमानं महार्हेण काञ्चनेन विराजत मुक्ताजालावृतेनादमुकुटेन महद्युतिं वज्रसंयोगसंयुक्तैर्महार्हमणिविग्रहैः हैमराभरणैश्चित्रैर्मनसेव प्रकल्पितैः महार्हक्षौमसंवीतं रक्षचन्दनरूषितं स्वनुलिप्तं विचित्राभिर्विविधाभिश्च भक्तिभिः विवृतैर्दर्शनीयैश्च रक्ताक्षैर्भीमदर्शनैः दीप्ततीक्ष्णमहादंश्रैः प्रलम्भदशनश्चदैः
शिरोभिर्दशभिर्वीरं भ्राजमानं महौजसं नानाव्यालसमाकीर्णैः शिखिरैरिव मन्दरं नीलाञ्जनशयप्रख्यं हारेणो रचिताजदां हारेणो रचिताजता पूर्णचन्द्राभवक्त्रेण सबलाकमिवाम्बुदं बहुभिर्बद्धकेयूरैश्चन्दनोत्तमरूषितैः प्राजमानां गदैः पीनैः पञ्चशीर्षैरिवोरगैः महति स्फाटिके चित्रे रत्नसंयोगसंस्कृते उत्तमास्तरणास्तीर्णे सूपविष्टं वरासने अलङ्कृताभिरत्यर्धं प्रमदाभिः समन्ततः वालह्यजनहस्ताभिरारास्समुपसेवितं दुर्धरेण प्रहस्तेन महापार्श्वेन रक्षसा मन्त्रिभिर्मन्त्रतत्त्वज्ञैर्मन्त्रतत्त्वैं तत्त्वज्ञैर्निकुम्भेन च मन्त्रिणा उपोपविष्टं रक्षोभिश्चतुर्भिर्बलदर्पितैः कृष्णं परिवृतं लोकं चतुर्भिरिव सागरैः मन्त्रिभिर्मन्त्रतत्त्वज्ञैरन्यैश्च शुभबुद्धिभिः अन्वास्वमानं सचिवैः सुरैरिव सुरेश्वरम् अपश्यद्राक्षसवतीं हनुमानति तेजसं विष्टितं मेरुशिखरे सतोयमिव तोयदं सतैः सम्पीड्यमानोऽपि रक्षोभिर्भीमविक्रमैः विस्मयं परमं गत्वा रक्षोदीपमवैक्षत भ्राजमानं ततो दृष्ट्वा हनुमान् राक्षसेश्वरं मनसा चिन्तयामास तेजसा तस्य मोहितः अहो रूपमहो धैर्यमहो सत्त्वमहो द्युतिः अहो राक्षसराजस्य सर्वलक्षणयुक्तता यद्यधर्मो न बलवान् स्यादयं राक्षसेश्वरः स्यादयं सुरलोकस्य सशक्रस्यापि रक्षिता अस्य क्रूरैर्नृशंसैश्च कर्मभिर्लोकिकुत्सितैः तेन बिभ्यति कल्वस्माल्लोकाः सामरदानवाः अयं ह्युत्सहते क्रुद्धः कर्तुमेकार्णवं जगतु इति चिन्तां बहुविधामकरोन्मतिमान् कपिः दृष्ट्वा राक्षसराजस्य प्रभावमिमतौजसः इति चिन्तां बहुविधामकरोन्मतिमान् कपिः दृष्ट्वा राक्षसराजस्य प्रभावमिव तौजसः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 49 सर्गः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमन्यत्नमास्थाय दुःखक्षयकरो भवाम्। तमुद्वीक्ष्य महाबाहुः पिङ्गाक्षं पुरतस्थितं रोषेण महताविष्टो रावणो लोकरावणः। तमुद्वीक्ष्य महाबाहुः पिङ्गाक्षं पुरतस्थितं रोषेण महताविष्टो रावणो लोकरावणः। शङ्काहतात्मा दद्यौ स कपीन्द्रं तेजसावृतं किमेष भगवान्नन्दी भवेत् साक्षादिहागतः। येन शप्तोऽस्मि कैलासे मया सञ्चालिते पुरा सोऽयं वानरमूर्तिः स्यात् किंचिद्भानोऽपि वासुरः। स राजा रोषतां राक्षः प्रहस्तं मन्त्रिसत्तमं कालयुक्तमुवाचेदं वचो विपुलमर्धवतु। दुरात्मा पृच्छ्यतामेष कुतः किं वास्य कारणं वनभङ्गे च को स्याद्दो राक्षसीनां च तज्जने।
मत्सुरीमप्रदुष्ट्यां वा गमने किं प्रयोजनम् आयोधने वा किं कार्यं पृच्छ्यतामेष दुर्मतिः रावणस्य वशश्रुत्वा प्रहस्तो वाक्यमब्रवीतु समास्वसिः भद्रन्ते नभिः कार्यात् त्वया कपे यदि तावत्त्वमिन्द्रेण प्रेषितो रावणारयं तत्त्वमाख्याहि मा भूत्ते भयं वा नरमोक्ष्यसे यदि वैश्रवणस्य त्वं यमस्य वरुणस्य च चाररूपमिदं कृत्वा प्रविष्टो न पुरीमिमां विष्णुना प्रेषितो वापि दूतो विजयकाङ्क्षिणा न हि ते वानरं तेजो रूपमात्रं तु वानरम् तत्त्वतः कथयस्वाद्य ततो वानरमोक्ष्यसे अनृतं वदतश्चापि दुर्लभं तव जीवितम् अदवायन्निमित्तं ते प्रवेशो रावणालये एवमुक्तो हरिश्रेष्ठः तदा रक्षो गणेश्वरम् अब्रवीन्नास्मि शक्रस्य यमस्य वरुणस्य वा धनदेन न मे संख्यं विष्णुना नास्मि चोदितम् जातिरेवमवत्वेषा वानरोऽहमिहागतः दर्शने राक्षसेन्द्रस्य दुर्लभे तदिदं मया वनं राक्षसराजस्य दर्शनार्थे विनाशिनम् ततस्ते राक्षसा प्राप्ता बलिनो युद्धकाङ्क्षिणः रक्षणार्थं तु देहस्य प्रतियुद्धमया रणे अस्त्रपाशैर्न शक्योऽहं बुद्धुं देवासुरैरपि पितामहो देववरो ममाप्येषौ विवागतः राजानं द्रष्टुकामेन मयास्त्रमनुवर्तितं विमुक्तो ह्यहमस्त्रेण राक्षसैत्वविपीडितः केनचिद्राज्यकार्येण सम्प्राप्तोऽस्मि तवान्तिकम् दूतोऽहमिति विज्ञो यो राघवस्यामि तौजसः श्रूयतां चापि वचनं मम पद्यमिदं प्रभो दूतोऽहमिति विज्ञेयो राघवस्यामि तौजसः श्रूयतां चापि वचनं मम पद्यमिदं प्रभो इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 50 सर्गः आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमन्यत्नमास्ताय दुःखक्षयकरो भव तं समीक्ष्य महासत्त्वं सत्त्ववान् हरिसत्तमः वाक्यमर्धवदव्यग्रस्तमुवाच दशाननं तं समीक्ष्य महासत्त्वं सत्त्ववान् हरिसत्तमः वाक्यमर्धवदव्यग्रस्तमुवाच दशाननम् अहं सुग्रीवसन्देशादिह प्राप्तस्तवालयम् राक्षसेन्द्रहरीशस्त्वां भ्राता कुशलमब्रवीतु भ्रातुशृणु समादेशं सुग्रीवस्य महात्मनः धर्मार्थोपहितं वाक्यमिह चामुत्तचक्षमं राजा दशरथो नाम रजकुञ्जरवाजिमान् पितेव बन्धुर्लोकस्य सुरेश्वरसमद्युतिः ज्येष्ठस्तस्य महाबाहुः पुत्रप्रियकरप्रभुः पितुर्निदेशान्निष्क्रान्तः प्रविष्टो दण्डकावनं लक्ष्मणेन सह भ्रात्रा सीतया चापि भार्यया रामो नाम महातेजा धर्म्यं पन्थानमाश्रितः तस्य भार्या वने नष्टा सीतापतिमनुव्रता वैदेहस्य सुता राज्ञो जनकस्य महात्मनः समार्गमानस्तां देवीं राजपुत्रः सहानुजः ऋष्यमूकमनुप्राप्तः सुग्रीवेन समागतः तस्य तेन प्रतिज्ञातं सीताया परिमार्गणं सुग्रीवस्यापि रामेण हरिराज्यं निवेदितं
ततस्तेन मृदे हत्वा राजपुत्रेण वालिनं सुग्रीवस्तापितो राज्ये हरुवृक्षाणां गणेश्वरः त्वया विज्ञातपूर्वश्च वाली वानरपुङ्गवः रामेण निहतः सङ्ख्येश्वरेणैकेन वानरः स सीतामार्गणे व्यग्रः सुग्रीवः सत्यसङ्गरः हरीन् सम्प्रेषयामास दिशः सर्वा हरीश्वरः तां हरीणां सहस्राणि शतानि नियुतानि च दिक्षु सर्वासु मार्गन्ते ह्यदश्चोपरि चाम्बरे वैनतेयसमा केचित् तत्रानिलोपमाः असङ्गगतयः शीघ्रा हरिवीरा महाबलाः अहं तु हनुमान् नाम मारुतस्यौरसः सीतायास्तु कृते तूर्णं शतयोजनमायतं समुद्रं लङ्घयित्यैव तान्दिदृक्षु इरिहागतः भ्रमता च मया दृष्टा गृहेते जनकात्मजा तद्भवान् दृष्टधर्मार्धस्तपकृतपरिग्रहः परदारान् महाप्राज्ञनोपरोद्धुं त्वमर्हसि न हि धर्मविरुद्धेषु बाह्यपायेषु कर्मसु मूलघातिषु संयन्ते बुद्धिमन्तो भवद्विदाः कश्च लक्ष्मणमुक्तानां रामकोपानुवर्तिनां शरणामग्रतस्तातुं शक्तो देवासुरेष्वपि न चापि त्रिषु लोकेषु राजन् विद्येत कश्चन राघवस्य व्यलीकय्यः कृत्वा सुखमवाप्नुयात् चित्रिकालहितं वाक्यं धर्म्यमर्धानुबन्धि च मन्यस्व नरदेवाय जानकी प्रतिदीयतां दृष्टा हीयं मया देवि लब्धं हि अदुर्लभम् उत्तरं कर्म यच्चेषं निमित्तं तत्र राघवः लक्ष्मीतेयं मया सीता तदा शोकपरायणा गुह्ययां नाभिजानासि पञ्चस्यामिव पन्नगीं नेयञ्जरयितुं शक्या सासुरैरमरैरपि विषसंसृष्टमत्यर्धं भुक्तमन्नमिवौजसा तपःसन्तापलब्धस्ते योऽयं धर्मपरिग्रहः न स नाशयितुं न्यायाम् आत्मप्राणपरिग्रहः अवध्यतां तपोभिर्यां भवान् समनुपश्यति आत्मनः सासुरैर्देवैर्हेतुस्तत्राप्ययं महान् सुग्रीवो न हि देवोऽयं नासुरो न च राक्षसः न दानवो न गन्धर्वो न यक्षो न च पन्नगः तस्मात् प्राणपरित्राणं कथं राजन् करिष्यसि न तु धर्मोपसंहारमधर्मफलसंहितं तदेव फलमन्वेति धर्मश्चाधर्मनाशनः प्राप्तं धर्मफलं तावद्भवता नात्र संशयः फलमस्याप्यधर्मस्य क्षिप्रमेव प्रपत्स्यसे क्षिप्रमेव प्रपत्स्यसे जनस्थानवदं बुद्ध्वा वालिवदं तदा रामसुग्रीवसंख्यं च बुद्धस्वहितमात्मनः कामं कल्वहमप्येकः सवाजिरथकुञ्जरां लङ्कां नाशयितुं शक्तस्तस्यैष तु न निश्चयः रामेण हि प्रतिज्ञातं हर्वृक्षगणसन्निधौ उत्पादनममित्राणं सीतायैस्तु प्रदर्शिता अपकुर्वन् हि रामस्य साक्षादपि पुरन्दरः न सुखं प्राप्नुयादन्यः किं पुनः त्वद्दिदो जनः यां सीतेत्यभिजानासि येयं तिष्ठति ते वसे
कालरात्रीति तां विद्धि सर्वालङ्का विनाशिनीं तदलं कालपाशेन सीता विग्रहरूपिणा स्वयं स्कन्दावसक्तेन क्षममात्मनि चिन्त्यताम् सतीं सीतायास्तेजसा दग्धां रामकोपप्रपीडितां दह्यमानामिमां पश्य पुरीं साट्टप्रतोलिकाम् स्वानि मित्राणि मन्त्रेश्च ज्ञातीन् भ्रातॄन् सुतान् हितान् भोगान् दारां च लङ्कां च मा विनाशमुपानया सत्यं राक्षसराजेन्द्र शृणुष्व वचनं मम रामदासस्य दूतस्य वानरस्य विशेषतः सर्वान् लोकान् सुसंहृत्य सुभूतान् सचराचरान् पुनरेव तदा सृष्टुं शक्तो रामो महायशः देवासुरनरेन्द्रेषु यक्षरक्षो गगेनुषां रक्षो गणेषु च देवासुरनरेन्द्रेषु रक्षो गणेषु च विद्याधरेषु दर्वेषु गन्धर्वेषु रगेषु च सिद्धेषु किन्नरेन्द्रेषु पतित्रिषु च सर्वतः सर्वभूतेषु सर्वत्र सर्वकालेषु नास्ति सः यो रामं प्रतियुध्येत विष्णुतुल्यपराक्रमं सर्वलोकेश्वरस्यैवं कृत्वा विप्रियमीदृशं रामस्य राजसिंहस्य दुर्लभं तव जीवितम् देवाश्च दैत्याश्च निशाचरेन्द्रगन्धर्वविद्याधरनागयक्षाः रामस्य लोकत्रयनायकस्य स्थातुं न शक्ताः समरेषु सर्वे ब्रह्मा स्वयंभो चतुराननो वा रुद्रस्त्रिनेत्रस्त्रिपुरान्तको वा इन्द्रो महेन्द्रसुरनायको वा त्रातुं न शक्ता युधि रामवध्यम् ससौष्ठवोपेतमदीनवादिनः कपेर्निशम्या प्रतिमो प्रियं वचः दशाननः कोपविवृत्तलोचनः समादिशत्तस्य वदङ्कमहाकपे सौष्ठवोपेतमदीनवादिनः कपेर्निशम्या प्रतिमो प्रियं वचः दशाननः कोपविवृत्तलोचनः समादिशस्तस्य वदं महाकपेः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 150 सर्गः आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा अनुमन्यत्नमास्ताया दुःखक्षयकरो भव तस्य तद्वचनं श्रुत्वा वानरस्य महात्मनः आज्ञापयत्तस्य वदं रावणक्रोधमूर्छितः तस्य तद्वचनं श्रुत्वा वानरस्य महात्मनः आज्ञापयत्तस्य वदं रावणक्रोधमूर्छितः वदे तस्य समाज्ञप्ते रावणेन दुरात्मना निवेदितवतो दौत्यं नानुमेने विभीषणः तं रक्षोऽधिपतिं क्रुद्धं तच्च कार्यमुपस्थितं विदित्वा चिन्तयामास कार्यं कार्यविदौ स्थितः निश्चितार्थस्ततः साम्ना पूज्यं चतुर्जिदग्रजम् उवाच हितमत्यद्धं वाक्यं वाक्यविशारदः क्षमस्वरोषं त्यज राक्षसेन्द्र प्रसीद वद्वाक्यमिदं शृणुष्व वदन्न कुर्वन्ति परावरज्ञा दूतस्य सन्दो वसुधाधिपेन्द्राः राजधर्मविरुद्धं च लोकवृत्तेश्च गर्हितं तव सदृशं वीरकपेरस्य प्रमापणम् धर्मज्ञश्च कृतज्ञश्च राजधर्मविशारदः
परावरज्ञो भूतानां त्वमेव परमार्धवितु गुह्यन्ते यदि रोषेण त्वादृशोऽपि विपश्चितः ततः शास्त्रविपश्चित्त्वं श्रम एव हि केवलं तस्मात् प्रसीद शत्रघ्नराक्षसेन्द्रदुरासदा युक्ता युक्तं विनिश्चित्य दूते दण्डो विधीयताम् विभीषणवच श्रुत्वा रावणो राक्षसेश्वरः रोषेण महताविष्टो वाक्यमुत्तरमब्रवीतु न पापानां वदे पापं विद्यते शत्रुसूदन तस्मादेनं वदिष्यामि वानरं पापकारिणम् अधर्ममूलं बहुदोषयुक्तमनार्यजुष्टं वचनं निशम्य उवाच वाक्यं परमार्थतत्त्वं विभीषणो बुद्धिमतां वरिष्ठः प्रसीद लङ्केश्वर राक्षसेन्द्रधर्मार्धयुक्तं वचनं शृणुष्व दूतानवद्या समयेषु राजन् सर्वेषु सर्वत्र वदन्ति सन्तः असंशयं शत्रुरयं प्रवृद्धः कृतं ह्यनेना प्रियमप्रमेयं न दूतवद्यां प्रवदन्ति सन्तो दूतस्य दृष्टा बहवो हि दण्डाः वैरोह्यमङ्गेषु कशाभिघातो मौल्यं तदा लक्ष्मणसन्निपातः ये दधान् हि दूते प्रवदन्ति दण्डान् वदस्तु दूतस्य ननश्रुतोऽपि कथञ्च धर्मार्धविनीतबुद्धिः परावरप्रत्ययनिश्चितार्धः भवद्भितः कोपवशे हि तिष्ठेत् कोपन्नियच्छन्ति हि सत्त्ववन्तः न धर्मवादेन च लोकवृत्तेन शास्त्रबुद्धिग्रहणेषु चापि विद्येष कश्चित्तव वीरतुल्यस्त्वं वृत्तमः सर्वसुरासुराणाम् न चाप्यस्य कपेर्गाते कञ्चित् पश्याम्यहं गुणं तेष्वयं पात्यतां दण्डो यरय्यं प्रेषितः कपिः साधुर्वा यदि वा साधुः परैरेष समर्पितः कुर्वन् परार्धं परवान्न दूतो वदमर्हति अपि चास्मिन् हते राजन्नान्यं पश्यामि खेचरम् यः यः पुनरागच्छेत् परं पारं महोदधेः तस्मान्नास्य वदे यत्नः कार्यः परपुरञ्जय भवान् सेन्द्रेषु देवेषु यत्नमास्तातुमर्हति अस्मिन् विनष्टेन हि दूतमन्यं पश्यामि यस्तौ नरराजपुत्रौ युद्धाय युद्धप्रियदुर्विनीता उद्योजमे दीर्घप्रदावरुद्धौ अस्मिन् हते वानरयोधमुख्ये सर्वापवादं प्रवदन्ति सर्वे न हि प्रपश्यामि गुणान्यसो वा लोकापवादो भवति प्रसिद्धः पराक्रमोत्साहमन्वसिनाञ्च सुरासुराणामपि दुर्जयेन त्वया मनोनन्दन नैऋतानां युद्धाय तिर्नाशयितुन्न युक्ता हिताश्च शूराश्च समाहिताश्च कुलेषु जाताश्च महागुणेषु मनस्विनः शस्त्रवृतां वरिष्ठाः कोट्यग्रतस्ते सुवृताश्च योधाः तदेकदेशेन बलस्य तावत् केचित्तवादेशकृतो भियान्तु तौ राजपुत्रौ विनिगृह्य मूढौ परेषु ते भावयितुं प्रभावम् निशाचराणामधिपोऽनुजस्य विभीषणस्योत्तमवाक्यमिष्टं जग्राहबुद्ध्या सुरलेखचतुर्महाबलो राक्षसराजमुख्यः क्रोधं च जातं हृदये निरुध्य विभीषणोक्तं वचनं सुपूज्य उवाच रक्षोऽधिपतिर्महात्मा विभीषणं शस्त्रवृतां वरिष्ठं क्रोधं च जातं हृदये निरुध्य विभीषणोक्तं वचनं सुपूज्य
उवाच रक्तोऽतिपतिर्महात्मा विभीषणं शस्त्रभृतां वरिष्ठम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 25 सर्गः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमन्यत्नमास्ताय दुःखक्षयकरो भव। तस्य तद्वचनं श्रुत्वा दशग्रीवो महाबलः देशकालहितं वाक्यं भ्रातुरुत्तरमब्रवीत्। तस्य तद्वचनं श्रुत्वा दशग्रीवो महाबलः देशकालहितं वाक्यं भ्रातुरुत्तरमब्रवीत्। सम्यगुक्तं हि भवता दूतवद्या विहर्गिता अवश्यन्तु वदादन्यः क्रियतामस्य निग्रहः। कपीनां किल लाङ्गूलमिष्टं भवति भूषणं तदस्य दीप्यतां शीघ्रं तेन दग्धेन गच्छतु। ततः पश्यत्विमं दीनमङ्गवैरोह्यकर्षितं सवित्तज्ञातयः सर्वे बान्धवाः सुहृज्जनाः। आज्ञापयद्राक्षसेन्द्रः पुरं सर्वं सशत्वरं लाङ्गूलेन प्रदीप्तेन रक्षोभिः परिणीयताम्। तस्य तद्वचनं श्रुत्वा राक्षसाः कोपकर्कशाः वेष्टयन्ति स्म लाङ्गूलं जीर्णैः कार्पासकैपटैः। संवेष्ट्यमाने लाङ्गूले व्यवर्धत महाकपिः शुष्कमिन्धनमासाद्य वनेष्विव हुताशनः। तेलेन परिशिच्यादतेऽग्निं तत्रावपातयन् लाङ्गूलेन प्रदीप्तेन राक्षसां स्थानपातयत्। स तु रोषपरीतात्मा बालसूर्यसमाननः लाङ्गूलं सम्प्रदीप्तं तु द्रष्टुं तस्य हनूमतः। सहस्त्रीबालवृद्धाश्च जग्मुप्रीता निशाचराः स भूयः सङ्गतैः क्रूरैर्राक्षसैर्हरिसत्तमः। निबन्धकृतवान् वीरस्तत्कालसदृशीं द्रुमतिं कामं खलु न मे शक्ता निबद्धस्यापि राक्षसाः। चित्वा पाशान् समुत्पत्य अन्यामहमिमान् पुनः। यदि भर्तृहितार्थाय चरन्तं भर्तृशासनात् बध्नन्ते ते दुरात्मनो न तु मे निष्कृतिः कृता। सर्वेषामेव पर्याप्तो राक्षसानामहं युधि किन्तु रामस्य प्रीत्यर्थं विषयिष्येऽहमीदृशं। लङ्का चारयितव्या वै पुनरेव भवेदिति रात्रौ न हि सदृष्टा मे दुर्गकर्मविधानतः। अवश्यमेव द्रष्टव्या मया लङ्का निशाक्षये कामं बद्धस्य मे भूयः पुच्छस्योद्दीपनेन च। पीडां कुर्वन्तु रक्षांसि न मेऽस्ति मनसः श्रमः। ततस्ते संवृताकारं सत्त्ववन्तं महाकपिं परिगृह्य ययुर्हृष्टा राक्षसा कपिकुञ्जरं शङ्खभेरीनिनादैस्तं घोषयन्तः स्वकर्मभिः। राक्षसा क्रूरकर्माणश्चारयन्ति स्म तां पुरीम्। अन्वीयमानो रक्षोभिर्ययौ सुखमरिन्दमः हनुमां चारयामास राक्षसानां महापुरीम्। अधा पश्यद्युमानानि विचित्राणि महाकपिः संवृतान् भूमिभागां च सुविभक्तां च चत्वरान्। विधिश्च गृहसम्बाधाः कपिशृङ्गाटकानि च तदा रद्योपरद्याश्च तदैव गृहकान्तरान्। गृहां च मेघसङ्काशां ददर्श पवनात्मजः चत्वरेषु चतुष्केषु राजमार्गे तदैव च। घोषयन्ति कपिं सर्वे चारीक इति राक्षसाः
स्त्रीबालवृद्धा निर्जग्मुस्तत्र तत्र कुतूहलात् तं प्रदीपितलाङ्गूलं हनुमन्तं दिदृक्षवः दीप्यमाने ततस्तस्य लाङ्गूलाग्रे हनुमतः राक्षस्यस्ताविरूपाक्षः शंसुर्देव्यास्तदप्रियं यस्त्वया कृतसंवादः सीते ताम्रमुखः कपिः लाङ्गूलेन प्रदीप्तेन स एष परिणीयते श्रुत्वा तद्वचनं क्रूरमात्मापहरणोपमं वैदेही शोकसन्तप्ता हुताशनमुपागमत् मङ्गलाभिमुखी तस्य सा तदासीन्महाकपेः उपतस्ते विशालाक्षी प्रयता हव्यवाहनं यद्यस्ति पतिशुश्रूषा यद्यस्ति चरितन्तपः यदि चास्त्येकपत्नीत्वं सीतो भव हनूमतः यदि किञ्चिदनुक्रोशः तस्य मय्यस्ति धीमतः यदि वा भाग्यशोषो मे सीतो भव हनूमतः यदि मामृतसम्पन्नां तस्समागमलालसां स विजानाति धर्मात्मा सीतो भव हनूमतः यदि यां तारयेदार्यः सुग्रीवः सत्यसङ्गरः अस्माद्दुःखामुसंरोधात् चीतो भव हनूमतः ततस्तीक्ष्णार्चिरव्यग्रः प्रदक्षिणशिखो नलः जज्ज्वालमृगशावाक्ष्याः शंसन्निव शिवं कपेः अनुमज्जनकश्चापि पुश्चानलयुतो निलः पवौ स्वास्त्यकरो देव्याः प्रालेयानिलशीतलः दह्यमाने च लाङ्गूले चिन्तयामास वानरः प्रदीप्तोऽग्निरयं कस्मान्न मां दहति पावकः दृश्यते च महाज्वालः न करोति च मेरुजं शिशिरस्येव सम्पातो लाङ्गूलाग्रे प्रतिष्ठितः अथवा तदिदं व्यक्तं यद्दृष्टं प्लवता मया रामप्रभावादाश्चर्यं पर्वतः सरितां पतौ यदि तावत् समुद्रस्य मैनाकस्य च धीमतः रामार्धं सम्भ्रमस्तादृक् किमग्निर्न करिष्यति सीता यच्चानृशंस्येन तेजसां राघवस्य च पितुश्च मम सख्येन न मां दहति पावकः भूयस्य चिन्तयामास मुहूर्तं कपिकुञ्जरः उत्पपादात वेगेन ननाद च महाकपिः पुरद्वारं ततः श्रीमान् शैलशृङ्गमिवोन्नतं विभक्तरक्तः सम्भातमाससादानिलात्मजः स भूत्वा शैलसङ्काशः क्षणेन पुनरात्मवान् ह्रस्वतां परमां प्राप्तो बन्धनान्यवशासयतु मुक्तश्चाभवत् श्रीमान् पुनः पर्वतसन्निभः वीक्षमाणश्च ददृशे परिगं तोरणाश्रितं सतं गृह्य महाबाहुः कालाय स परिष्कृतं रक्षिणस्तान् पुनः सर्वान् शोधयामास मारुतिः सतान्निहत्वा रणचण्डविक्रमः समीक्षमाणः पुनरेव लङ्कां प्रदीप्तलाङ्गूलकृतार्चिमाली प्रकाशतादित्य युवार्चिमाली सतान्निहत्वा रणचण्डविक्रमः समीक्षमाणः पुनरेव लङ्कां प्रदीप्तलाङ्गूलकृतार्चिमाली प्रकाशतादित्य युवार्चिमाली इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 53 सर्गः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमन्यत्नमास्ताय दुःखक्षयकरो भव।
वीक्षमाणस्ततो लङ्कां कपिकृतमनोरथः वर्तमानसमुत्साहः कार्यशेषमचिन्तयतु वीक्षमाणस्ततो लङ्कां कपिकृतमनोरथः वर्धमानसमुत्साहः कार्यशेषमचिन्तयतु किन्नु कल्ववशिष्टं मे कर्तव्यमिह साम्प्रतं यदेषां रक्षसां भूयः सन्तापजननं भवेत् वनं तावत् प्रमदितं प्रकृष्टा राक्षसा हताः बलैकदेशः क्षपितः शेषं दुर्गविनाशनं दुर्गे विनाशिते कर्म भवेत् सुखपरिश्रमम् अल्पयत्नेन कार्येऽस्मिन् मम स्यात् सफलश्रमः यो ह्ययं ममलाङ्गूले दीप्यते हव्यवाहनः अस्य सन्तर्पणं न्याय्यं कर्तुमेभिर्गृहोत्तमैः ततः प्रदीप्तलाङ्गूलः सविद्युदिवतो यदः भवनाग्रेषु लङ्काया विचचार महाकपिः गृहात् गृहं रक्षसानामुद्यानानि च वानरः वीक्षमाणो ह्यसंत्रस्तः प्रासादां च चचारसः अवप्लुत्य महावेगप्रहस्तस्य निवेशनम् अग्निं तत्र स निक्षिप्य श्वसनेन समो बली ततोऽन्यत्पुप्लुवे वेश्महापार्श्वस्य वीर्यवान् मुमोच हनुमानग्निं कालानलसिकोपमं वज्रदंशस्य च तथा पुप्लुवे च महाकपिः सुखस्य च महातेजाः सारणस्य च धीमतः तदा चेन्द्रजितो वेश्म ददाह अरियूधपः जम्बुमालेः सुमालेश्च ददाह भवनं ततः रश्मिकेतोश्च भवनं सूर्यशत्रोस्तदैव च ह्रस्वकर्णस्य दंशस्य रोमशस्यस्य च रक्षसः युद्धोन्मत्तस्य मत्तस्य ध्वजग्रीवस्य रक्षसः व्युद्युज्जिह्वस्य घोरस्य तदा हस्तिमुखस्य च करालस्य पिशाचस्य शोणिताक्षस्य चैव हि कुम्भकर्णस्य भवनं मकराक्षस्य चैव हि यज्ञचत्रोश्च भवनं ब्रह्मचत्रोस्तदैव च नरान्तकस्य कुम्भस्य निकुम्भस्य दुरात्मनः वज्जयित्वा महातेजा विभूषण गृहं प्रति क्रममाणक्रमेणैव ददाह हरिपुङ्गवः तेषु महार्हेषु भवनेषु महायशाः गृहेषु वृद्धिमता वृद्धिं ददाह स महाकपिः सर्वेषां समतिक्रम्य राक्षसेन्द्रस्य वीर्यवान् आससादातलक्ष्मीवान् रावणस्य निवेशनं ततस्तस्मिन् गृहे मुख्ये नानारत्नविभूषिते मेरुमन्दरसङ्कासे सर्वमङ्गलशोभिते प्रदीप्तमग्निमुत्सृज्य लाङ्गूलाग्रे प्रतिष्ठितं ननाद हनुमान् वीरो युगान्तजलदो यथा श्वसनेन च संयोगादतिवेगो महाबलः कालाग्निरिव जज्वालप्रावर्धत हुताशनः प्रवृद्धमग्निं प्रवणस्तेषु वेश्मस्वचारयतु अवोच्छ्वसनसंयोगादतिवेगो हुताशनः तानि काञ्चन जालानि मुक्तामणिमयानि च भवनान्यवशीर्यन्तरत्नवन्ति महान्ति च तानि भग्नविमानानि निपेतुर्वसुधातले भवनानि वसिद्धानामम्बरात् पुण्यसंशये संजज्ञेतुमुलस्यब्दो राक्षसानां प्रदावतां स्वगृहस्य परित्राणे भग्नोत्साहोर्जितश्रियां नूनमेषोऽग्निरायातः कपिरूपेण हायिति क्रन्दत्यमृतमस्तु
क्रन्दत्यः सहसा पेतुस्तनन्धयधरा स्त्रियः काश्चिदग्निपरीतेभ्यो ह्यर्मेभ्यो मुक्तमोर्जजाः पतन्त्यो रेजिरेभ्रेभ्यः सौदामिन्य युवाम्बरात् वज्रविद्रुमवैडूर्यमुक्तारजतसंसितान् विचित्रान् भवनान् धातून् स्यन्दमानान् ददर्शसः नाग्निस्तृप्यति क्राष्टानां तृणानां हरियूदपः नाग्नेर्नापि विशस्तानां राक्षसानां वसुन्धरा क्वचित् किं सुखसङ्कासाः क्वचिच्चाल्मलिसन्निवाः क्वचित् कुङ्कुमसङ्कासाः सिकावस्नेश्चकासिरे हनुमता वेगवता वानरेण महात्मना लङ्कापुरं प्रदग्धद्दन्तद्रुद्रेण त्रिपुरं यदा ततस्तु लङ्कापुरपर्वताग्रे समुत्थितो वीरपराक्रमोऽग्निः प्रसार्य चूडावलं प्रदीप्तो हनुमता वेगवता विसृष्टः युगान्तकालानलतुल्यवेगः समारुतोऽग्निर्ववृद्धे दिविस्पृक् विदूमरश्मिर्भवनेषु सक्तो रक्षःशरीराज्यसमर्पितार्चिः आदित्यकोटिसदृशस्सु तेजा लङ्कां समस्तां परिवार्य तिष्ठन् शब्दैरनेकैरशनिप्ररूढैर्बिन्दन्निवाण्डं प्रभवौ महाग्निः तत्राम्बरदग्निरतिप्रवृद्धो रोक्षप्रभकिङ्कुशपुष्पचूडः निर्वाणधूमाकुलराजयश्च नीलोत्पलावा पशकाशिरे प्रभाः तत्राम्बरादग्निरतिप्रवृद्धो रोक्षप्रभकिंसुकपुष्पचूडः निर्वाणधूमाकुलराजयश्च नीलोत्पलाभा प्रचकाशिरेभ्राः वज्रीमहेन्द्रस्थितशेश्वरो वा साक्षाद्यमो वा वरुणो नीलो वा रुद्रोऽग्निरर्कोदनरश्च सोमो रुद्रोऽग्निरर्कोदनयश्च सोमो न वानरोऽयं स्वयमेव कालः किं ब्रह्मणः सर्वपितामहस्य सर्वस्य धातुश्चतुराननस्य यः गतो वानररूपधारी रक्षोपसंहारकरप्रकोपः किं वैष्णवं वा कपिरूपमेत्य रक्षो विनाशय परं सुतेजः अनन्तमव्यक्तमचिन्त्यमेकं स्वमाययाप्साम्प्रतमागतं वा इत्येवमूचुर्बहवो विशिष्टा रक्षो गणास्तत्र समेत्य सर्वे सप्राणिसङ्गां सगृहां सवृक्षां दग्धां पुरीं तां सहसा समीक्ष्य ततस्तु लङ्का सहसा प्रदग्धा स राक्षसा सास्वरदासनागा सपक्षिसङ्गा समृगा सपक्षिसङ्गा समृगा ससुक्मुगा सवृक्षां रुरोदधीना तुमुलं सशब्दम् आतातः पुत्रककान्तमित्रः जीवितं भोगयुतं सुपुण्यं रक्षोभिरेवं बहुधा प्रबुद्भिः रक्षोभिरेवं बहुधा ब्रुवद्भिः शब्दकृतो घोरतरः सुमीभः शब्दकृतो घोरतरः सुभीमः हुताशनज्वालसमावृता स अतप्रवीरा परिवृत्तयोधा हनुमतक्रोधबलाभिभूता बभूव सापोपहतेव लङ्का ससम्भ्रमत्रस्तविषन्न राक्षसां समुज्ज्वलज्वालहुता सलाङ्कितां ददर्श लङ्कां हनुमान् महामानाः स्वयम्भुकोपोपहतामिवावनिम् भङ्क्त्वा वनं पादपरत्नसङ्कुलम् अत्वा तु रक्षांसि महान्ति संयुगे दग्ध्वा पुरीं तां
रत्नमालिनीं तस्थौ हनुमान् पवनात्मजः कपिः त्रिकूटशृङ्गाग्रतले विचित्रे प्रतिष्ठितो वानरराजसिंहः प्रदीप्तलाङ्गूलकृतार्चिमाली व्यराजतादित्य इवां सुमाली स राक्षसांस्तान् सुबहूंश्च हत्वा वनं च भङ्क्त्या बहुपादपन्तत् विसृज्य रक्षो भवनेषु चाग्निं जगाम रामं मनसा महात्मा ततो महात्मा हनुमान् मनस्वी निशाचराणां क्षतकृत्कृतार्धः निशाचराणां रामस्य नादस्य जगत्त्रयाणां श्रीपादमूलं मनसा जगाम ततस्तु तं वानरवीरमुख्यं महाबलं मारुततुल्यवेगं महामतिं वायुसुतं वरिष्ठं प्रतुष्टुवुर्देवगणाश्च सर्वे भङ्क्त्वा वनं महातेजा हत्वा रक्षांसि संयुगे दग्ध्वा लङ्कापुरीं रम्यां रराजस महाकपिः तत्र देवाः स गन्धर्वाः सिद्धाश्च परमर्षयः दृष्ट्वा लङ्कां प्रदग्धां तां विस्मयं परमं गताः तं दृष्ट्वा वानरश्रेष्ठं हनुमन्तं महाकपिं कालाग्निरिति संचिन्त्य सर्वभूतानि तत्रसु देवाश्च सर्वे मुनिपुङ्गवाश्च गन्धर्वविद्याधरकिन्नराश्च भूतानि सर्वाणि महान्ति तत्र जग्मुःपरां प्रीतिमतुल्यरूपां देवाश्च सर्वे मुनिपुङ्गवाश्च गन्धर्वविद्याधरकिन्नराश्च भूतानि सर्वाणि महान्ति तत्र जग्मुःपरां प्रीतिमतुल्यरूपाम् इत्यार्षे श्रीमद्रामायणे वाल्मीकिये आदिकाव्ये सुन्दरकाण्डे चतुःपञ्चाशः सर्गः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमन्यत्नमास्थाय दुःखक्षयकरो भव लङ्कां समस्तां सन्दीप्य लाङ्गूलाग्निं महाबलः निर्वापयामास तथा समुद्रे हरिसत्तमः लङ्कां समस्तां सन्दीप्य लाङ्गूलाग्निमहाबलः निर्वापयामास तथा समुद्रे हरिसत्तमः सन्दीप्यमानां विध्वस्तां त्रस्तरक्षो गणां पुरीम् अवेक्ष हनुमान् लङ्कां चिन्तयामास वानरः तस्याभूः समाहांस्त्रासः कृस्ता चात्मन्यजायतां लङ्कां प्रदहता कर्म किं स्युत्कृतमिदं मया धन्यास्ते पुरुषश्रेष्ठा ये बुद्ध्या कोपमुत्थितं निरुन्धन्ति महात्मानो दीप्तमग्निमिवाम्भसा क्रुद्धपापन्न कुर्यात् कः क्रुद्धो हन्यात् गुरूनपि क्रुद्धपरुषया वाचा नरः साधु न दिक्षिपेतु वाच्या वाच्यं प्रकृपितो न विजानाति कर्षिचित् नाकार्यमस्ति क्रुद्धस्य नावाच्यं विद्यते क्वचित् यः समुत्पतितं क्रोधं क्षमयैव निरस्यति रदोगरस्त्वचञ्जीर्णां स वै पुरुष उच्यते दिगस्तु मां सुदुर्बुद्धिं निर्लज्जं पापकृत्तमम् अचिन्तयित्वा तां सीतामग्निदं स्वामिघातकं यदि दग्धा त्वयं लङ्का नूनमार्यापि जानकी दग्धा तेन मया भर्तुर्हतं कार्यमजानता तत्कार्यमवसादितं मया हि दहता लङ्कां न सीता परिरक्षिता ईषत्कार्यमिदं कार्यं कृतमासीन्न संशयः तस्य क्रोधाभिभूतेन मया मूलक्षयः कृतः
विनष्टा जानकी नूनं न ह्यदग्धप्रदुष्यते लङ्कायां कश्चिदुद्देशः सर्वा भस्मीकृता पुरी यदि तद्विहतं कार्यं मम प्रज्ञा विपर्ययात् यहैव प्राणसन्न्यासो ममापि ह्यद्य रोचते किमग्नौ निपतां यद्य अहोस्विद्बडभामुखे शरीरमाहो सत्त्वानां दग्निसागरवासिनां कथं हि जीवता शक्यो मया द्रष्टुं हरीश्वरः तौ वा पुरुषशार्दूलौ कार्यसर्वस्वघातिनां मया खलु तदेवेदं रोषदोषात् प्रदितं त्रिषु लोकेषु कपित्वमनवस्थितं दिगस्तु राजसंभावमनीशमनवस्थितम् ईश्वरेणापि यद्रागान्मया सीता न रक्षिता विनष्टायान्तु सीतायान्ताउभौ विनशिष्यतः तयोर्विनाशे सुग्रीवः सबन्धुर्विनशिष्यति एतदेव वचः श्रुत्वा भरतो भ्रातृवत्सलः धर्मात्मा सह शत्रुघ्नः कथं शक्ष्यति जीवितुम् इक्ष्वाकुवंशे धर्मिष्ठे गतेन शमसंशयं भविष्यन्ति प्रजा सर्वाः शोकसन्तापपीडिताः तदहं भाग्यरहितो लुप्तधर्मार्धसङ्ग्रहः रोषदोषपरीतात्मा व्यक्तं लोकविनाशनः इति चिन्तयतस्तस्य निमित्तान्युपपेदिरे पूर्वमप्युपलब्धानि साक्षात् पुनरचिन्तयेत् अथवा चारु सर्वाङ्गी रक्षिता स्वेन तेजसा न नशिष्यति कल्याणी नाग्निरग्नौ प्रवर्तते न हि धर्मात्मनस्तस्यां भार्याममिततेजसः स्वचारित्राभिगुप्तां तां स्प्रष्टुमर्हति पावकः नूनं रामप्रभावेन वैदेह्या सुकृतेन च यन्मां दहनकर्मायं नादहद्दव्यवाहनः त्रयाणां भरतादीनां भ्रातॄणां देवता च यां रामस्य च मनः कान्ता सा कथं विनशिष्यति यद्वा दहनकर्मायं सर्वत्र प्रभुरव्ययः न मे दहति लाङ्गूलं कदमार्यां प्रदक्ष्यति पुनश्च चिन्तयत्तत्र हनुमान् विस्मितस्तदा हिरण्यनाभस्य गिरेर्जलमध्ये प्रदर्शनं तपसा सत्यवाक्येन अनन्यत्वाच्च भर्तिरी अपि सा निर्दहेदग्निं न तामग्निप्रदक्ष्यति सतता चिन्तयंस्तत्तदेव्या धर्मपरिग्रहं शुश्राव हनुमान् वाक्यं चारणानां महात्मनाम् अहो खलु कृतं कर्म दुष्करं हि हनूमताम् अग्निं विसृजतावेक्षं भीमं राक्षससद्मिनीं प्रपलायितसक्षस्त्री बालवृद्धसमाकुलां जनकोलाहलाद्वाता क्रन्दन्ते व्रादिकन्दरे दग्धेयं नगरी सर्वा साट्टप्राकारतोरणाम् जानकी न च दग्धेति विस्मयोद्भुत एव नः स निमित्तैश्च दुष्टार्दैः कारणैश्च महागुणैः ऋषिवाक्यैश्च हनुमान् अभवत् प्रीतमानसः ततः कविप्राप्तमनोरथार्धः तामक्षतां राजसुतां विदित्वा प्रत्यक्षतस्तां पुनरेव दृष्ट्वा प्रतिप्रयाणाय मतिं चकार ततः कविप्राप्तमनोरथार्धस्तामक्षतां राजसुतां विदित्वा प्रत्यक्षतस्तां पुनरेव दृष्ट्वा प्रतिप्रयाणापमतिञ्चिकार ततः कविप्राप्तमनोरथार्धः तामक्षतां राजसुतां विदित्वा प्रत्यक्षतस्तां पुनरेव दृष्ट्वा
पतिप्रयाणाय मतिञ्चकार। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे पञ्चपञ्चाशः सर्गः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमां हनुमन्यत्नमास्ताय दुःखक्षयकरो भव। ततस्तु शिंसुपामूले जानकीं पर्यवस्थिताम् अभिवाद्या ब्रवीद्दिष्ट्या पश्यामि त्वामिहाक्षताम्। ततस्तु शिंसुपामूले जानकीं पर्यवस्थिताम् अभिवाद्या ब्रवीद्दिष्ट्या पश्यामि त्वामिहाक्षताम्। ततस्तं प्रस्थितं सीता वीक्षमाणा पुनः पुनः वस्तुस्नेहान्वितं वाक्यं हनुमन्तमभाषत। काममस्य त्वमेवैकः कार्यस्य परिसाधने पर्याप्तः परवीरघ्न यशस्यस्ते बलोदयः। पर्याप्तः परवीरघ्न यशस्यस्ते बलोदयः। शरैः सुसङ्कुलां कृत्वा लङ्कां परबलार्दनः। मान्नयेद्यदि काकुत्स्थः तत्तस्य सदृशं भवेत्। तद्यदा तस्य विक्रान्तमनुरूपं महात्मनः। भवेदाहवसूर्यस्य तदात्ममुपपादय। तदद्वोपहितं वाक्यं प्रसृतं हेतुसंहितं। निशम्य हनुमांस्तस्या वाक्यमुत्तरमब्रवीत्। क्षिप्रमेष्यति काकुत्स्थो हर्वृक्षप्रवरैर्वृतः। यस्ते युधि विजित्यारीन् शोकं व्यपनयिष्यति। एवमाश्वास्य वैदेहीं हनुमान् मारुतात्मजः। गमनाय मतिं कृत्वा वैदेहीमभ्यवादयत्। ततः स कपिशार्दूलः स्वामी सन्दर्शनोत्सुकः। आरुरोह गिरिश्रेष्ठमरिष्टमरिमर्दनः। तुङ्गपद्मकजुष्टाभिर्नीलाभिर्वनराजिभिः। सोत्तरीयमिवाम्बोधैः शृङ्गान्तरविलम्बिभिः। बोध्यमानमिव प्रीत्या दिवाकरकरैः शुभैः। उन्मिषन्तमवधूतैर्लोचनैरिव धातुभिः। तोयौगनिस्वनैर्मन्द्रैः प्रादीपमिव सर्वतः। प्रगीतमिव निःस्पष्टैर्नानाप्रस्रवणस्वनैः। देवदारुभिरुच्चैरोर्ध्वबाहुमिव स्थितं। प्रपातजलनिर्घोषैः प्राकृष्टमिव सर्वतः। वेपमानमिवास्यामैः कम्पमानैः शरद्घनैः। वेणुभिर्मारुतोद्धूतैः कूजन्तमिव कीचकैः। निःश्वसन्तमिवामर्षात् घोरैराशीविषोत्तमैः। निहारकृतगम्भीरैर्ध्यायन्तमिव गह्वरैः। मेघपातनिभैपादैः प्रक्रान्तमिव सर्वतः। जृम्भमाणमिवाकाशे शिखरैरभ्रमादिभिः। कूटश्च बहुधा कीर्णैः शोभितं बहुकन्धरैः। सालतालास्वकर्णैश्च वंशैश्च बहुविर्वृतं। लतावितानैर्विततैः पुष्पवद्भिरलङ्कृतं। नानामृगगणाकीर्णं दाशु निष्यन्दभूषितं। बहुप्रस्रवणोपेतं शिलासञ्चयसङ्कटं। महर्षियक्षगन्धर्वकिन्नरोरगसेवितं। लतापादपसंवादं सिंहाद्युषितकन्दरम्। व्याघ्रसङ्गसमाकीर्णं स्वादुमूलफलोदकं। तमारुरोह हनुमान् पर्वतं पवनात्मजः। रामदर्शनशीघ्रेण प्रहर्षेणाभिचोदितः।
तेन पादतलाक्रान्ता रम्येषु गिरिशानुषु सघोषाः समशीर्यन्तशिलाचूर्णीकृतास्ततः सतमारुह्य शैलेन्द्रं व्यवर्धत महाकपिः दक्षिणादुत्तरं पारं प्रार्थयल्लवणाम्बसः अधिरुह्य ततो वीरः पर्वतं पवनात्मजः ददर्श सागरं भीमं मीनोरगनिवेशितं ससमारुवाकाशं मारुतस्यात्मसम्भवः प्रपेदे हरिशार्दूलो दक्षिणादुत्तरां दिशं सतता पीडतस्तेन कपिना पर्वतोत्तमः रराससहतैर्भूतैः प्रविशन् वसुधातलं कम्पमानैश्च शिखरैः पततद्भिरपि च द्रुमैः तस्योरुवेगोन्मदिताः पादपापुष्पशालिनः निपेतुर्भूतले रुग्धाः शक्रायुधयता ह्यवां कन्दरोदरसंस्थानां पीडितानां महौजसां सिंहानां निनदो भीमो नभो बिन्दन् सशुश्रुवे नमो बिन्दन् सशुश्रुवे सस्तव्या विद्धवसना व्याकुलीकृतभूषणाः विद्याधर्यः समुत्पेतुः सहसा धरणीधरात् अतिप्रमाणा बलिनो दीप्तजिह्वा महाविशाः निपीडितशिरोग्रीवा व्यवेष्टन्तमहाहयः किन्नरोरगगन्धर्वयक्षविद्याधरास्तदा पीडितं तन्नगवरं त्यक्त्वा गगनमास्थिताः न च भूमिधरः श्रीमान् बलिना तेन पीडितः सवृक्षशिखरोदग्रः प्रविवेश रसातलं दशयोजनविस्तारः 30 योजनमुच्चितः धरण्यां समतां यातः स बभूव धराधरः सलिलङ्गयुषुर्भीमं सलीलं लवणार्णवं कल्लोलास्पालवेलान्तमुत्पपातनभो हरिः सलिलङ्गयुषुर्भीमं सलीलं लवणार्णवं कल्लोलास्पालवेलान्तमुत्पपातनभो हरिः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 56 सर्गः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमां हनुमन्यत्तमास्ताय दुःखक्षयकरो भवाम्। सचन्द्रकुमुदं रम्यं सार्ककारण्डवं शुभं तिस्यश्रवणकादम्बमभ्रशैवालशाश्वतं शाद्वलं न चन्द्रकुमुदं रम्यं सार्ककारण्डवं शुभं तिस्यश्रवणकादम्बमभ्रशैवालशाद्वलं पुनर्वसुमहामीनं लोहिताङ्गमहाग्रहम् ऐरावतमहाद्वीपं स्वातिहंसविलोलितं वातसङ्घातजातोर्मिचन्द्रांशु शिशिराम्भुवतु भुजङ्गयक्षगन्धर्वप्रबुद्धकमलोत्पलं हनुमान्मारुतगतिर्महानौरिव सागरम् अपारमपरिश्रान्तः पुप्लुवे गगनार्णवं ग्रसमान इवाकाशं तारादिपमिवोल्लिखन् अरण्यवसरक्षत्रं गगनं सर्कमण्डलं मारुतस्यात्मजः श्रीमान् कपिर्व्योमचरो महान् हनुमान् मेघजालानि विकर्षन्निव गच्छति पाण्डरारुणवर्गानि नीलमाञ्जिष्टकानि च हरितारुणवर्णानि महाभ्रानि चकाशिरे प्रविशन्नभ्रजालानि निष्क्रामंश्च पुनः पुनः प्रच्छन्नश्च प्रकाशश्च चन्द्रमा इव लक्ष्यते विविधाभ्रगणापन्नगोचरो धवलाम्बरः
दृश्यादृश्यतनुर्वीरः तदा चन्द्रायतेऽम्बरे तार्क्ष्यायमानो गगने बभासे वायुनन्दनः धारयन्मेघवृन्दान्निष्पतंश्च पुनः पुनः नदन्नादेन महता मेघस्वनमः स्वनः प्रवरन् राक्षसान् हत्वा नानुमिस्राव्य चात्मनः आकुलां नगरीं कृत्वा व्यदयित्वा च रावणम् अर्दयित्वा बलं घोरं वैदेहीमभिवाद्य च आजगां महातेजाः पुनर्मध्येन सागरं पर्वतेन्द्रं सुनाभं च समुपस्पृश्य वीर्यवान् ज्यामुक्तैव नाराचो महावेगोऽभ्युपागतः स किञ्चिदनुसम्प्राप्तः समालोक्य महागिरिं महेन्द्रं मेघसङ्काशं ननादहरिपुङ्गवः सपूरयामास कपिर्दिशो दशसमन्ततः नदन्नादेन महता मेघस्वनमहास्वनः सतं देशमनुप्राप्तः सुहृद्दर्शनलालसः ननादहरिशार्दूलो लाङ्गूलं चाप्यकम्पयत् तस्य नानद्यमानस्य सुवर्णचरिते पथि फलतीवास्य घोषेण गगनं सर्कमण्डलं ये तु तत्रोत्तरे तीरे समुद्रस्य महाबलाः पूर्वं सविष्टिता शूरा वायुपुत्रदिदृक्षवः महतो वायुनुन्नस्य तोयदस्येव गर्जितं शुश्रुवस्ते तदा घोषमारुवेगं हनूमतः ते दीनवदना सर्वे शुश्रुवः कारणौकसः वानरेन्द्रस्य निर्घोषं पर्जन्यनिनदोपमं निशम्यनतो नादं वानरास्ते समन्ततः बभूवुरुत्सुकाः सर्वे सुहृद्दर्शनकाङ्क्षिणः जाम्बवांस्तु हरिश्रेष्ठः प्रीतिसंवृष्टमानसः उपामन्त्रहरीन् सर्वानिदं वचनमब्रवीत् सर्वदा कृतकार्योऽसौ हनुमान्नात्तसंशयः न ह्यस्याकृतकार्यस्य नाद एवं विभो भवेत् तस्य बाहुरुवेगं च निनादं च महात्मनः निशम्य हरयो हृष्टाः समुत्पेतुस्ततः तेन गाग्रान्नगाग्राणि शिखरानि च प्रहृष्टा समपद्यन्त हनुमन्तं दिदृक्षवः ते प्रीता पादपाग्रेषु गृह्या शाखासु पुष्पिताः वासांसीव प्रकाकाश्च समाविद्यन्त वानराः गिरिगह्वरसंलीनो यदा गर्जति मारुतः एवं जगर्ज बलवान् हनुमान् मारुतात्मजः तमब्रगणसङ्कासमापतन्तं महाकपिं दृष्ट्वा ते वानरा सर्वे तस्तु प्राञ्जलयस्तदा ततस्तु वेगवांस्तस्य गिरेर्गिरिनिवः कपिः निपपात महेन्द्रस्य शिखरे पादपाकुले हर्षेणापूर्यमाणोऽसौ रम्ये पर्वतनिर्घरे छिन्नपक्ष इवाकाशात् पपात धरणीधरः ततस्ते प्रीतमनसः सर्वे वानरपुङ्गवाः हनुमन्तं महात्मानं परिवार्योपतस्थिरे परिवार्य च ते सर्वे परां प्रीतिमुपागताः प्रहृष्टवदना सर्वे तमरोगमुपागतम् उपायनानि चादाय मूलानि च फलानि च पत्यर्चयन् हरिश्रेष्ठं हरयो मारुतात्मजम् हनूमांस्तु गुरून् वृद्धान् जाम्बवत्प्रमुखांस्तदा कुमारमन्दमङ्गदं चैव सोवन्दत महाकपिः सताभ्यां पूजितः पूज्यः कपिभिश्च प्रसादितः दृष्टा सीतेति विक्रान्तः संक्षेपेऽन्यनिवेदयत् निससाद च हस्तेन गृहीत्वा वालिनः सुतं
रमणीये वनोद्देशे महेन्द्रस्य गिरेस्तदा हनुमानब्रवीदृष्टस्तदा तान् वानरर्षभान् अशोकवनिका संस्था दृष्टा सा जनकात्मजा रक्ष्यमाणा सुघोराभिराक्षसीभिरनिन्दिता एकवेणीधरा दीना रामदर्शनलालसा उपवासपरिश्रान्ता जटिला मलिनाकृशा ततो दृष्टेति वचनं महार्दमृतोपमं निशम्य मारुते सर्वे मुदिता वानराभवन् क्ष्वेलं त्यन्ये नदं त्यन्ये गद्यन्त्यन्ये महाबलाः चक्रुक्किलिकिला मन्ये प्रतिगद्यन्ति चापरे केचुदुच्छ्रित्तलाङ्गूलाः प्रहृष्टा कपिकुञ्जराः अचन्तायत दीर्घानि लाङ्गूलानि प्रविव्यदुः अपरे च हनुमन्तं वानरोत्तमम् आप्लुत्य गुरुशृङ्गेभ्यः संस्पृशन्ति स्म हर्षिताः आप्लुत्य गुरुशृङ्गेभ्यः संस्पृशन्ति स्म हर्षिताः उक्तवाक्यं हनुमन्तमङ्गदस्तमदाब्रवीतु सर्वेषां हरिवीराणां मध्ये वचनमुत्तमम् सत्त्वे वीर्येण ते कश्चित् समो वानरविद्यते यदवप्लुत्य विस्तीर्णं सागरं पुनरागतः अहो स्वामिनि ते भक्षिरहो वीर्यमहो धृतिः दृष्ट्या दृष्टा त्वया देवी रामपत्नी यशस्विनी दिष्ट्या त्यक्षति काकुत्सः शोकं सीतावियोगजम् ततोऽङ्गदं हनुमन्तं जाम्बवन्तं च वानराः परिवार्य प्रमुदिता द्वेजिरे विपुलाः शिलाः श्रोतुकामाः समुद्रस्य लङ्घनं वानरोत्तमां दर्शनं चापि लङ्कायाः सीताया रावणस्य च तस्तु प्राञ्जलयः सर्वे हनुमद्वदनोन्मुखाः तस्थौ तत्राङ्गदः श्रीमान् वानरैर्बहुभिर्वृतः उपास्यमानो विबुधैर्दिवि देवपतिर्यथा हनुमता कीर्तिमता यशस्विना तदाङ्गदेनाङ्गदबद्धबहूनां हनुमता कीर्तिमता यशस्विना बद्धबहूनां हनुमता कीर्तिमता यशस्विना तदाङ्गदेनाङ्गदबुद्धबाहुनां मुदा तदाध्यासितमुन्नतं महीधराग्रं ज्वलितं श्रिया भवतु हनुमता कीर्तिमता यशस्विनां तदाङ्गदेनाङ्गदबुद्धबाहुनां मुदा तदाध्यासितमुन्नतं महीधराग्रं ज्वलितं श्रिया भवतु। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 57 सर्गः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमन्यत्नमास्ताय दुःखक्षयकरो भव। ततस्तस्य गिरे शृङ्गे महेन्द्रस्य महाबलाः हनुमत्प्रमुखा प्रीतिं हरयो जग्मुरुत्तमां। ततस्तस्य गिरे शृङ्गे महेन्द्रस्य महाबलाः हनुमत्प्रमुखा प्रीतिं हरयो जग्मुरुत्तमां। तन्ततः प्रतिसंवृष्टः प्रीतिमन्तं महाकपिं जाम्बवान् कार्यवृत्तान्तमुपृच्छदनिलात्मजं। कथं दृष्टा त्वया देवी कथं वा तत्र वर्तते तास्यां वास कथं वृत्तः क्रूरकर्मा दशाननः।
तत्त्वतः सर्वमेतन्नः प्रब्रूहि त्वं महाकपे श्रुतार्थाश्चिन्तयिष्यामो भूयः कार्यविनिश्चयम् यच्चार्धस्तत्र वक्तव्यो गतैरस्माभिरात्मवान् रक्षितव्यं च यत्तत्र तद्भवान् व्याकरोतु नः स नियुक्तस्ततस्तेन सम्प्रहृष्टतनूरुहः प्रणम्य शिरसा देव्यै सीतायै प्रत्यभाषत प्रत्यक्षमेव भवतां महेन्दाग्रात् कमाप्लुतः प्रत्यक्षमेव भवतां महेन्दाग्रात् कमाप्लुतः उददेर्दक्षिणं पारं काङ्क्षमाणः समाहितः गच्छतश्च हि मे घोरं विघ्नरूपमिवाभवतु काञ्चनं शिखरं दिव्यं पश्यामि सुमनोहरं चितं पन्तानमावृत्य मेने विघ्नं च तन्नगम् उपसङ्गम्य तं दिव्यं काञ्चनं नगसत्तमं कृता मे मनसा बुद्धिर्भेत्तव्योऽयं यदि मयेति च प्रहतं च मया तस्य लाङ्गूलेन महागिरेः शिखरं सूर्यसङ्काशं व्यशीर्यत सहस्रदा व्यवसायं च तं बुद्ध्वा सहोवाच महागिरिः पुत्रेति मधुरां वाणीं मनः प्रह्लादयन्निव पितृव्यं चापि मां विद्धि सकायं मातरिस्वनः मैनाकमिति विख्यातं निवसन्तं महोदधौ पक्षवन्तः पुरा पुत्र बभूवुः पर्वतोत्तमाः चन्दतः पृथिवीं चेरुर्बाधमानाः समन्ततः श्रुत्वा नगानां चरितं महेन्द्रपाकशासनः चिच्छेद भगवान् पक्षान् वज्रेणैषां सहस्रशः अहं तु मोक्षितस्तस्मात् तव पित्रा महात्मना मारुतेन तदा वत्स प्रक्षिप्तोऽस्मि महार्णवे रामस्य च मया साह्ये वर्तितव्यमरिन्दमा रामो धर्मवृतां श्रेष्ठो महेन्द्रसमविक्रमः एतत् श्रुत्वा वचस्तस्य मैनाकस्य महात्मनः कार्यमावेद्य तु गिरेरुद्यतं च मनो मम तेन चाहमनुज्ञातो मैनाकेन महात्मना स चाप्यन्तर्हितः शैलो मानुषेण वपुष्मता शरीरेण महाशैलशैलेन च महोदधौ उत्तमं जवमास्ताय शेषं पन्तानमास्थितः ततोऽहं सुचिरं कालं वेगेनाभ्यगमं पति ततः पश्याम्यहं देवीं सुरसां नागमातरं समुद्रमध्ये सा देवी वचनं मामभाषत मम भक्षप्रदिष्टस्व ममरैर्हरिसत्तमाम् अतस्त्वां भक्षयिष्यामि विहितस्त्वं चिरस्य मे एवमुक्तः सुरसया प्राञ्जलिप्रणतस्थितः विवर्णवदनो भूत्वा वाक्यं चेदमुदीरयन् रामो दाशरथि श्रीमान् प्रविष्टो दण्डकावनं लक्ष्मणेन सह भ्रात्रा सीतया च परन्तपः तस्य सीताहृता भार्या रावणेन दुरात्मना तस्याः सकाशं दूतोऽहं गमिष्ये रामशासनात् कर्तुमर्हसि रामस्य साहाय्यं विषये सति अथवा मैथिलीं दृष्ट्वा रामं चाक्लिष्टकारिणम् आगमिष्यामि ते वक्त्रं सत्यं प्रतिशृणोमि ते एवमुक्ता मया सा तु सुरसा कामरूपिणी अब्रवीन्नातिवर्तेत कच्चिदेशवरो मम एवमुक्तः सुरसया दशयोजनमायतः ततोऽर्धगुणविस्तारो बभूवाहं क्षणेन तु मत्प्रमाणादिकं चैव व्यादितं तु मुखन्तया तद्दृष्ट्वा व्यादितं चास्यं ह्रस्वं ह्यकरवं वपुः तस्मिन् मुहूर्ते च पुनर्बभूवाङ्गुष्ठमातृकः
अभिपत्यासु तद्वक्त्रं निर्गतोऽहं ततः क्षणात् अब्रवीस्वरसा देवी स्वेन रूपेण मां पुनः अर्धसिद्ध्यै हरिश्रेष्ठ गच्छ सौम्य यदा सुखं समानय च वैदेहीं राघवेन महात्मना सुखी भव महाबाहो प्रीतास्मि तव वानर ततोऽहं साधु साध्वीति सर्वभूतैः प्रशंसितः ततोऽन्तरिक्षं विपुलं प्लुतोऽहं गरुडो यथा छाया मे निगृहीता च न च पश्यामि किञ्चन सोऽहं विगतवेगस्तु दिशो दश विलोकयन् न कञ्चित् तत्र पश्यामि येन मे पहृता गतिः ततो मे बुद्धिरुत्पन्ना किन्नाम गगने मम ईदृशो विघ्नवुत्पन्नो रूपं यत्र न दृश्यते अधोभागेन मे दृष्टिः शोचता पातिता मया ततो द्राक्षमहं भीमां राक्षसीं सलिलेशयां प्रहस्य च महानादमुक्तोऽहं भीमया तया अवस्थितमसम्भ्रान्तमिदं वाक्यमशोभनं क्वासि गन्ता महाकाय क्षुदिताया ममेप्सितः भक्षप्रीणय मे देहं शिरमाहारवर्जितम् बाणमित्येव तां वाणीं प्रत्यगृह्णामहं ततः आस्य प्रमाणादधिकं तस्याः कायमपूरयम् तस्याच्चास्यं महद्भीमं वर्धते मम भक्षणे न च मां साधु बुबुधे मम वा निकृतं कृतम् ततोऽहं विपुलं रूपं संक्षिप्य निमिषान्तरात् तस्या हृदयमादाय प्रपतामि नभस्थलं सा विसृष्टभुजा भीमा पपातलवणाम्बसी मया पर्वतसङ्काशा निवृत्तहृदया सती शृणोमि खगतानां च सिद्धानां शारणैः सह राक्षसे सिंहिका भीमा क्षिप्रं हनुमता हता तां हन्त्वा पुनरेवाहं कृत्यवाद्ययकं स्मरन् गत्वा चाहं महाध्वानं पश्यामि नगमण्डितं दक्षिणं तीरमुदधेर्लङ्का यत्र च शशापुरीम् असन्धिनकरे याते रक्षसां निलयं पुरम् प्रविष्टोऽहमविज्ञातो रक्षोभिर्भीमविक्रमैः तत्र प्रविशतश्चापि कल्पान्तगणसन्निभा अट्टहासं विमुच्यन्ति नारीकाप्युत्थिता पुरः जिगांसन्तीं ततस्तान्तु जलदग्निशिरोरुहाम् सव्यमुष्टिप्रहारेण पराजित्य सुभैरवां प्रदोषकाले प्रविशं भीतयाहं तयोदितः अहं लङ्कापुरी वीरा निर्जिता विक्रमेण ते यस्मात्तस्माद्विदेतासि सर्वरक्षां सशेषतः तत्राहं सर्वरात्रं तु विचिन्वन् जनकात्मजां रावणान्तःपुरगतो न चापश्यं सुमध्यमां ततः सीतामपश्यस्तु रावणस्य निवेशने शोकसागरमासाद्यानपारमुपलक्षये शोचता च मया दृष्टं प्राकारेण समावृतं काञ्चनेन विकृष्टेन गृहोपवनमुत्तमम् सप्रकारमवप्लुत्य पश्यामि बहुपादवम् अशोकवनिका मध्ये शिंशुपापादपो महान् समारुह्य च पश्यामि काञ्चनं कदलीवनम् अदूरे शिंशुपावृक्षात् पश्यामि वरवर्णिनीं श्यामां कमलपत्राक्षीं उपवासकृशाननां तदेकवासः संवीतां रजोद्वस्तशिरोरुहां शोकसन्तापदीनाङ्गीं सीतां रतृहिते स्थितां
राक्षसीभिर्नृपारुभिः क्रूराभिरभुसंवृतां मांसशोणितवक्षाभिर्व्याघ्रीभिर्हरिणीमिव सा मया राक्षसी मध्ये तज्जमाना मुहुर्मुहुः एकवेणीधरदीना मृत्युचिन्तापरायणा भूमिशय्या विवर्णाङ्गी पद्मिनी वहिमागमे रावणाद्विनिवृत्तार्धा मर्तव्यकृतनिश्चया कथञ्चिन्मृगशावाक्षी तूर्णमासादिता मया तां दृष्ट्वा तादृशीं नारीं रामपत्नीं यशस्विनीं तत्रैव शिंशुपावृक्षे पश्यन्नहमवस्थितः ततो हलहलाशब्दं काशीनूपरमिश्रितं शृणोम्यधिकगम्भीरं रावणस्य निवेशने ततोऽहं परमोद्विग्नः स्वं रूपं प्रतिसंहरन् अहं तु शिंशुपावृक्षे पक्षीव गगने स्थितः ततो रावणश्च महाबलः तन्देशं समनुत्प्राप्ता यत्र सीता भवस्थिता तद्दृष्ट्वादवरारोहा सीता रक्षो महाबलम् सङ्कुच्योरुस्तनौ पीना बाहुभ्यां परिरभ्य च व्यत्रस्तां परमोद्विग्नां वीक्षमाणां ततस्ततः त्राणं किञ्चिदपश्यन्तीं वेपमानां तपस्विनीं तामुवाच दशग्रीवः सीतां परमदुःखिताम् अवाच्चिरा प्रपतितो हनुमन् यस्वमामिति इति चेत्त्वं तु दर्पाणां नाभिनन्दसि गर्विते द्वौ मासावन्तरं सीते पास्यामि रुधिरं तव एतत् श्रुत्वा वचस्तस्या रावणस्य दुरात्मनः उवाच परमक्रुद्धा सीतावचनमब्रवीत् सीतावचनमुत्तमं राक्षसादमरामस्य भार्यामविततेजसः इक्ष्वाकुकुलनादस्य स्नुषां दशरथस्य च अवाच्यं वदतो जिह्वा कथन्न पतिता तव किञ्चिद्वीर्यं तव नार्यामो यो मां भर्तुरसन्निधौ अपहृत्यागतः पापा तेन दुष्टो महात्मना न त्वं रामस्य सदृशो दास्येऽप्यस्य न युज्यसे यज्ञीयः सत्यवादी च रागस्रागी च राघवः जानक्या परुषं वाक्यामेव मुक्तो दशाननः जज्ज्वला सहसा कोपाच्युतास्तैव पावकः विवर्त्य नयने क्रूरे मुष्टिमुद्यम्य दक्षिणं मैथिलीं हन्तुमारब्धः स्त्रीभिर्हाहाकृतं तदा स्त्रीणामद्या समुत्पत्त्या तस्य भार्या दुरात्मनः मरो मन्दोदरी नाम तया स प्रतिषेधितः उक्तश्च मधुरां वाणीं तया समदनार्दितः सीतया तव किं कार्यं महेन्द्रसमविक्रमाम् देवगन्धर्वकन्याभिर्यक्षकन्याभिरेव च सार्धं प्रभो रमस्येह सीतया किं करिष्यसि ततस्ताभिः समेताभिर्नारीभिः स महाबलः प्रसाद्य सहसा नीतो भवनं स्वं निशाचरः याते तस्मिन् दशग्रीवे राक्षस्यो विकृताननाः सीता निर्वस्य वासुर्वाक्तैः क्रूरैः सुदारुणैः तृणुवद्भाषितं तासां गणयामास जानकी गर्जितं च तदा तासां सीतां प्राप्य निरर्धकं वृथा गर्जितनिश्चेष्टा राक्षस्य पिशितासनाः रावणाय संस्तुप्ताः सीताद्यवचितं महतु ततस्ता सहिता सर्वा विहता सा निरुध्यमाः परिक्षिप्य समन्तात्तां निद्रावशमुपागताः तासु सैव प्रसुप्तासु सीता भर्तृहिते रता विलप्य करुणं दीना प्रशोष सुदुःखितां तासामद्या समुत्थाय त्रिजटा वाक्यमब्रवीत्
आत्मानं खाददक्षिप्रं न सीता विनशिष्यति जनकस्यात्मजा साध्वी स्नुषा दशरथस्य च स्वप्नो ह्यद्य मया दृष्टो दारुणो रोमहर्षणः रक्षसां सविनाशाय भर्तुरस्याजयाय च अलमस्मात् परित्रातुं राघवाद् राक्षसीगणम् अभियाचामवैदेहीमेतद्धि मम रोचते यस्याह्येवं यदस्वप्नो दुःखिताया प्रदृश्यते सा दुःखैर्विविधैर्मुक्ता सुखमाप्नोत्यनुत्तमम् प्रणिपातप्रसन्ना हि मैथिली जनकात्मजा ततः सा ह्रीमती बाला भर्तुर्विजयहर्षिता अवोचद्यदि तद्यं भयेयं शरणं हि वा ताञ्चाहं तादृशीं दृष्ट्वा सीताया दारुणां दशां चिन्तयामास विक्रान्तो न च मे निर्वृतं मनः सम्भाषणार्थं च मया जानक्या च चिन्तितो विधिः इक्ष्वाकूणां हि वंशस्तु ततो मम रप्सतो मम पुरस्कृतः श्रुत्वा तु गदितां वाचं राजर्षिगणपूजितां प्रत्यभाषतमां देवी बाष्पैपहितलोचनां कस्तङ्केन कथञ्चेह प्राप्तो वानरपुङ्गवां का च रामेण ते प्रीतिस्तन्मे संसितुमर्हसि तस्यात् तद्वचनं श्रुत्वा ह्यहमभ्यब्रुवं वचः देवी रामस्य भर्तुस्ते सहायाभीव विक्रमः सुग्रीवो नाम विक्रान्तो वानरेन्द्रो महाबलः तस्य मां विद्धि भृत्यत्वं हनुमन्तमिहागतं भर्त्राहं प्रहितस्तुभ्यं रामेणाक्लिष्टकर्मणा इदं च पुरुषौ व्याघ्रः श्रीमान् दाशरथि स्वयम् अङ्गुलीयमभिज्ञानमुदा तुभ्यं यशस्विनीं तदिच्छामि त्वया ज्ञप्तं देवि किं करणान्यहम् रामलक्ष्मणयोः पार्श्वं नयामि त्वां किमुत्तरम् एतत् श्रुत्वा विदित्वा च सीता जनकनन्दिनीम् आह रावणमुत्साद्य राघवो मान्नयत्विति प्रणम्य शिरसा देवी महमार्यामनिन्दितां राघवस्य मनोह्लादमभिज्ञानमयाशिषम् अधमामब्रवीत् सीता गृह्यतामयमुत्तमः मनिर्येण महाबाहु रामस्त्वां बहुमन्यते इत्युक्त्वा तु वरारोह मणिप्रवरमद्भुतं प्रायच्छत्परमोद्विग्ना वाचा मां सन्दिदेशः ततस्तस्यै प्रणम्याहं राजपुत्रैर्समाहितः प्रदक्षिणं परिक्राममहाभ्युद्गतमानसः उक्तोऽहं पुनरेवेदं निश्चित्य मनसा तया हनुमन्मम वृत्तान्तं वक्तुमर्हसि राघवे यदा श्रुत्यैव न चिरात् तावुभौ रामलक्ष्मणौ सुग्रीवसहितौ वीरा उपेयातां तदा कुरु यद्यन्यदा भवेदेवद्यौ मासौ जीवितं मम न मां रक्षति काकुत्सो म्रिये साहमनादवतु तच्छ्रुत्वा करुणं वाक्यं क्रोधो मामभ्यवर्तत उत्तरं च मया दृष्टं कार्यशेषमनन्तरं ततो वर्धतमेकायस्तदा पर्वतसन्निभः युद्धकाङ्क्षी वनं तच्च विनाशयितुमारभे तद्भग्नं वनषण्डं तु भ्रान्तस्तमृगद्विजं प्रतिबुद्धा निरीक्षन्ते राक्षस्यो विकृताननाः मां च दृष्ट्वा वने तस्मिन् समागम्य ततस्ततः ताः समभाग्यता क्षिप्रं रावणाया च चक्षिरे राजन्वनमिदं दुर्गं तव भग्नं दुरात्मना वानरेण ह्यविज्ञाय तव वीर्यं महाबला
दुर्बुद्धेस्तस्य राजेन्द्र तव विप्रियकारिणः वदमाज्ञापय क्षिप्रं यदासौ विलयं व्रजेतुं तच्छ्रुत्वा राक्षसेन्द्रेण विसृष्टा वृषदुर्जयाः राक्षसा किङ्करा नाम रावणस्य मनोनुगाः तेषामशीतिसाहस्रं शूलमुद्गरपाणिनाम् मया तस्मिन् वनोद्देशे परिगेन निषूदितं तेषां तु हतशेषाये ते गत्वा लघुविक्रमाः निहतं च महत्सैन्यं रावणाया च चक्षिरे ततो मे विद्युरुत्पन्ना चैत्यप्रासादमाक्रमम् तत्रस्तान् राक्षसान् हत्वा शतं स्तम्भेन वै पुनः ललामभूतो लङ्कायाः स च विध्वंसितो मया ततः प्रहस्तस्य सुतं जम्बुमालिनमादिशतु राक्षसैर्बहुभिः सार्धं घोररूपैर्भयानकैः तमहं बलसम्पन्नं राक्षसं रणकोविदं परिगेनातिघोरेण सोदयामि सहानुगम् तच्छ्रुत्वा राक्षसेन्द्रस्तु मन्त्रिपुत्रान् महाबलान् पदातिबलसम्पन्नान् प्रेषयामास रावणः परिगेनैव तान् सर्वान् नयामि यमसाधनं मन्त्रिपुत्रान् हतान् श्रुत्वा समरे लघुविक्रमान् पञ्चसेनाग्रगान् शूरान् प्रेषयामास रावणः तानहं सहसैन्यान् वै सर्वान् व्याप्यसूदयम् ततः पुनर्दशग्रीवः पुत्रमक्षं महाबलं बहुभिराक्षसैः सार्धं प्रेषयामास रावणः तन्तुमन्दोदरी पुत्रं कुमारं रणपण्डितं कः साकं समुत्क्रान्तं पादयोश्च गृहीतवान् चर्मासिनं शतगुणं भ्रामयित्वा व्यपेशयम् तमः क्षमागतं भग्नं निशम्यशदशाननः तत इन्द्रजितं नाम द्वितीयं रावणः सुतं व्याधिदेशसुसंक्रुद्धो बलिनं युद्धदुर्मदं तच्चाप्यहं बलं सर्वं तञ्च राक्षसपुङ्गवं नष्टौ यशं रणे कृत्वा परं हर्षमुपागमं महता हि महाबाहुः प्रत्ययेन महाबलः प्रेषितो रावणेनैव सह वीरैर्मरोत्कटैः विषह्यं हिमहं बुद्ध्वा स्वसैन्यं चावमर्दितं ब्रह्मणास्त्रेण स तु मां प्राबध्नाच्चातिवेगितः रज्जुभिश्चाभिबध्नन्ति ततो मां तत्र राक्षसाः रावणस्य समीपं च गृहीत्वा मामुपानयन् दृष्ट्वा सम्भाषितश्चाहं रावणेन दुरात्मना पृष्टश्च लङ्कागमनं राक्षसानां च तं वदं तत्सर्वं च मया तत्र सीतार्धमिति जल्पितम् अस्याहं दर्शनाकाङ्क्षी प्राप्तस्त्वद्भवनं विभो मारुतस्यौरसः पुत्रो वानरो हनुमानहं रामदूतं च मां विद्धि सुग्रीवसचिवं कपिं सोऽहं दूत्येन रामस्य त्वः सकाशमिहागतः सुग्रीवश्च महातेजाः सत्त्वां कुशलमब्रवीतुं धर्मार्धकामसहितं हितं पद्यमुवाच च वसतो ऋष्यमूके मे पर्वते विपुलद्रुमे राघवो रणविक्रान्तो मित्रत्वं समुपागतः तेन मे कथितं राज्ञा भार्या मे रक्षसाहृता तत्र साहाय्यमस्माकं कार्यं सर्वात्मना त्वया मया च कथितं तस्मै वालिनश्च वदं प्रति तत्र साहाय्यहेतोर्मे समयं कर्तुमर्हसि वालिना हृतराज्येन सुग्रीवेण सह प्रभुः चक्रेऽग्निसाक्षिकं संख्यं राघवः सह लक्ष्मणः तेन वालिनमुत्पाट्य शरेणैकेन संयुगे वानराणां महाराजः कृतः सप्लवतां प्रभुः तस्य साहाय्यमस्माभिः कार्यं सर्वात्मनातिह तेन
प्रस्तापितस्तुभ्यं तेन तस्य साहाय्यमस्माभिः कार्यं सर्वात्मना त्विह तेन प्रस्तापितस्तुभ्यं समीपमिह मर्मतः क्षिप्रमाणीयतां सीता दीयतां राघवाय च यावन्नहरयो वीरा विदधन्ति बलं तव वानराणां प्रभावो हि न केन विदितः पुरा देवतानां सकाशञ्च ये गच्छन्ति निमन्त्रिताः इति वानरराजस्त्वामहेत्यभिहितो मया मामैक्षत ततः क्रुद्धः चक्षुषा प्रदहन्निव तेन वद्योऽहमाज्ञप्तो रक्षसा रौद्रकर्मणा मत्प्रभावमविज्ञाय रावणेन दुरात्मना ततो विभीषणो नाम तस्य भ्राता महामतिः तेन राक्षसराजोऽसौ याचितो मम कारणात् नैवं राक्षसशार्दूलत्वज्जतामेष निश्चयः राजशास्त्रव्यहेतो हि मार्गः संसेव्यते त्वया दूतवध्याननदृष्टा हि राजशास्त्रेषु राक्षसा दूतेन वेदितव्यं च यदार्थं हितवादिनां सुमहत्यपराधेऽपि दूतस्यातुलविक्रमः विरूपकरणं दृष्टं न वदोऽस्तीह शास्त्रतः विभीषणेनैव मुक्तो रावणः सन्दिदेशतान् राक्षसानेतदेवास्य लाङ्गूलां दह्यतामिति ततस्तस्य वचः श्रुत्वा मम पुच्छं समन्ततः वेष्टितं सेनवल्कैश्च जीर्णैः कार्पासजैपटैः राक्षसा सिद्धसन्नाहः ततस्ते चण्डविक्रमाः तदा दह्यन्तमे पुच्छं निघ्नन्तः काष्ठमुष्टिभिः वध्यस्य बहुभिप्पासैर्यन्ति तस्य च राक्षसैः ततस्ते राक्षसासूरा बद्धं मामग्निसंवृतम् अघोषयन् राजमार्गे नगरद्वारमागताः ततोऽहं सुमहद्रूपं संक्षिप्य पुनरात्मनः मुमोचयित्वा तं बन्धं प्रकृतिस्तस्थितः पुनः आयसं परिगं गृह्य तानि राक्षंस्यसोदयं ततस्तन्नगरं द्वारं वेगनाप्लुतवानहम् पुच्छेन च प्रदीप्तेन तां पुरीं साट्टगोपुरां दहाम्यहमसम्भ्रान्तो युगान्ताग्निरिवौ प्रजाः ततो मे ह्यभवन् त्रासो लङ्कां दग्धां समीक्ष्यतु विनष्टा जानकी व्यक्तं न ह्यदग्धप्रदृश्यते लङ्कायां कश्चिदुद्देशः सर्वा भस्मीकृता पुरी दहता च मया लङ्कां दग्धा सीता न संशयः रामस्य हि मयं महत्कार्यं मयेदं विदितीकृतम् इति शोकसमाविष्टः चिन्तामहमुपागतः अदहं वाचमश्रौषं चारणानां शुभाक्षरां जानकी न च दग्धेति विस्मयो दन्तभाषिणां ततो मे बुद्धिरुत्पन्ना श्रुत्वा तामद्भुतां गिरम् अदग्धा जानकी त्वेव निमित्तैश्चोपलक्षिता दीप्यमाने तुलाङ्गूले न मां दहति पावकः हृदयं च प्रहृष्टं मे वातास्वरविगन्धिनः तैर्निमित्तैश्च दुष्टार्दैः कारणैश्च महागुणैः ऋषिवाक्यैश्च सिद्धार्थैरभवं हृष्टमानसः पुनर्दृष्ट्वा च वैदेहीं
विसृष्टश्च तया पुनः ततः पर्वतमासाद्य तत्रारिष्टमहं पुनः प्रतिप्लवनमारेवे युष्मद्दर्शनकाङ्क्षया ततः पवनचन्द्रार्का सिद्धगन्धर्वसेवितं पन्तानमहमाक्रम्य भवतो दृष्टवानिह राघवस्य प्रभावेन भवताञ्चैव तेजसा सुग्रीवस्य च कार्यार्थं मया सर्वमनुष्ठितम् एतः सर्वं मया तत्र यदावदुपपादितम् अत्र यन्न कृतं शेषं तत्सर्वं क्रियतामिति एतः सर्वं मया तत्र यदावदुपपादितम् अत्र यन्न कृतं शेषं तत्सर्वं क्रियतामिति। इत्यार्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 85 सर्गः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमन्यत्नमास्ताय दुःखक्षयकरो भव। एवमेतत्पुरावृत्तम् आख्यानं भद्रमस्तु वः प्रह्याहरत विश्रब्दं बलं विष्णो प्रवर्धतां लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः येषामिन्दीवरस्यामो हृदये सुप्रतिष्ठितः काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी देशोऽयं क्षोभरहितो ब्राह्मणाः सन्तु निर्भयाः काले कावेरी वर्धतां काले काले वर्षतु वासवः श्रीरङ्गनादो जयतु श्रीरङ्गश्रीश्च वर्धतां स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीं महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु। यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व पुरुषोत्तमः। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यः सकलं परस्मै नारायणायेति समर्पयामि श्रीमन्नारायणायेति समर्पयामि। श्रीरघुनन्दनपरब्रह्मणे नमः। ॐ शान्तिः शान्तिः शान्तिः।